स्थम दाविद्ये काक्षरं भवति तदे दत्तारकं भवति तदे उपाचितव्यं विज्ञेयं गर्भादिता गर्भादितारणं गायत्री छंदः सदाशिव ऋषिः दत्तात्रेयो देवता वटबीजस्तमिव दत्तबीजस्तम सर्वग सर्वं जगत दत्तबीजस्तम सर्वं जगत एतद् देवाक्षरं व्याख्यातम् दत्तात्रेय षडक्षर मन्त्रः व्याख्यास्य षडक्षरम् ॐ इति प्रथमं श्रीमिति द्वितीयं ह्रीमिति तृतीयं क्लीमिति चतुर्थं व्लोमिति पञ्चमं व्लोमिति पञ्चमं द्रामिति षडं द्रामिति षटकं द्रामिति षटकं षडक्षरोऽयं भवति सर्वसम्पत् वृद्धिकरी भवति सर्वसम्पत् वृद्धिकरी भवति सर्वसिद्धि सर्वसम्पत् वृद्धिकरो भवति योगानुभवो भवति योगानुभवो भवति गायत्री छन्दः सदाशिव देवता दत्तात्रेयो देवता ॐ श्रीं ह्रीं क्लीं ग्रों द्राम् इति षडाक्षरोऽयं भवति द्रामित्युक्त्वा वा दत्त